श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् पञ्चाशत्तमं दशकम्। वत्सासुरवधवर्णनम् बकासुरवधवर्णनं च तरलमधुकृद्वृन्दे वृन्दावनेथ मनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधर सखो देवः श्रीमन्दिचेरिथ धारयन् कवलमुरलीवेत्रन् नेत्राभिरामतनुद्युतिः विहित जगते रक्षल्लक्ष्मीकराम्बुजालालितम् ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी ललितधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकम् क्वचन दिवसे दैत्यौ वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छौ विच्छाय तोस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितम् तमथ चरणे बिभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपितक्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् निपतन जवक्षुण्णक्षोणीरुहक्षतकानने दिवि परिमिलद्वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्यूर्ध्वं कुतः कुसुमावलिः निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति दनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयन्नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुपातपे तपनतनया पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्भकं खलु विस्मृतम् क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगिलन्नग्निप्रख्यं पुनः धृतमुद्वमन् दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो हलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य ददारतम् सपदि सहजां सन्दृष्टौ वामृतां खलु पूतनाम् अनुजमघवप्यग्रे गत्वा प्रतीक्षितुमेव वां शमननिलयय्याते तस्मिन् बके सुमनोगणे किरति सुमनो वृन्दौ वृन्दावनाद्गृहमय्यथा ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्य राधारूढामोदमुदीक्षितः
जनित जननी नन्दानन्दः समीरणमन्दिर प्रथित वसते शौरे दूरीकुरुष्व ममामयान्। इति श्रीमन्नारायणीये वत्सासुरवधवर्णनं बकासुरवधवर्णनं चेति पञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकपञ्चाशत्तमं दशकम् अघासुरवधवर्णनम्। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिप्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशदेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चतिं त्रिभुवनपावनं व्रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्तविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः आघासुरो न्यरुणदखाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनूर्गुहानिभप्रसारितप्रथितमुखस्य कानने मुखोदरौ विहरणकौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशत् पन्नगोदरं क्वथन्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनौ विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलः विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्थमास्थितं महासुरप्रभव महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन नृतुरथो जगुत्सुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषी स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरले नितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैकुमारकान् बुभोजितत्रिदश गणैर्मुदा नुतः सुखासनं त्विह तव गोपमण्डले मखासनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरे निलय गदा प्रपाहि माम् इति श्रीमन्नारायणीये अघासुरवधवर्णनं नाम एकपञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्विपञ्चाशत्तमं दशकं ब्रह्मकृतवत्सापहारवर्णनम् अन्यावतारनिकरेषु निरीक्षितन्ते भूमातिरेकमभिवीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमना सपरोक्षभावम् निन्येथ वत्सकगणान् प्रवितत्य मायाम् वत्सानवीक्ष विवशे पशुपोत्करेतान् आनेतु कामैव धातृमतानुवर्ती त्वं सामि भुक्तकबलो गतवांस्तदानीं
भुक्तांसि रोधित सरोज भवः कुमारान् वत्सायितस्तदनुगोपगणायितस्त्वं शिक्यादिभाण्डमुरलीगबलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययात बहुधा व्रजमाययाथ त्वामेव शिक्य कवलादिमयं दधानः भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिरपि गोपवधूमयीभिः आसादितोऽसि जननीभिरतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशा स्वकीयं मत्वा तनूज इति रागभरौ वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुम् प्रीत्यय्ययोर्न कियतीं वनिताश्च गावः एवं प्रतिक्षणविजृम्भितहर्षभारनिःशेषगोपगणलालितभूरिमूर्तिम् त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातनवत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणेर्विमूढे प्रादेदृशः प्रतिनवान् मकुटाङ्गदादिभूषां चतुर्भुजयुजुस् सजलाम्बुधाभान् प्रत्येकमेव कमला परिलालिताङ्गान् भोगीन्द्रभोगशयनानयनाभिरामान् लीलामिलीतसदृशः सनकादियोगिव्यासेवितान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष धाता मायानिमग्नहृदयो विमुमोह यावत् एको बभूवित तदा कबलार्थपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवति धातरि धामयाते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात् इति श्रीमन्नारायणीये ब्रह्मकृतवत्सापहारवर्णनं नाम 250तमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते। नारायणाखिलगुरु भगवन्नमस्ते। अथ 350तमं दशकं धेनुकासुरवधवर्णनम्। अतीत्य बाल्यं जगतां पते त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष वत्सावनमुत्सवेन प्रावर्तथा गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुराधीश तव प्रवृत्तिः गोत्रापरित्राणकृतेव तेर्नः तदेव देवा प्रभतास्तदा यत् कदापि रामेण समौ वनान्ते वनश्रियौ वीक्ष चरन् सुखेन श्रीरामनाम्ना स्वसखस्य वाचा मोदादगाधेनुककाननं त्वम् उत्तालताले निवहे त्वदुक्त्या बलेन धूतेऽथ बलेन दोर्भ्याम् मृदुः खुरश्चाभ्यपतत् पुरस्तात् फलोत्करो धेनुकदानवोऽपि समुद्यतो धैनुकपालनेऽहं कथौ वधन्धनैनुकमध्य कुर्वे इत्येव मत्वा ध्रुवमग्रजेन सुरौघयोद्धारमजीघनस्त्वम्
तदीयभृत्यानपि जम्बुकत्वेनोपागतानग्रजसंयुतस्त्वं जम्बूफलानीव तदा निरास्तः तालेषु खेलन् भगवन्निरास्तः विनिघ्नति त्वय्यथ जम्बुकौखं स नामकत्वाद्वरुणस्तदानीम् भयाकुलो जम्बुकनामधेयं श्रुतिप्रसिद्धौ व्यथितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमध्येति सुरेऽनुतस्त्वं सत्यं फलं जातमिहेतिहासे बालैः समन्ताल फलान्यभुङ्क्ताः मधुद्रुवसृन्ति बृहन्ति तानि फलानि मेदो भरभृन्ति भुक्त्वा तृप्तैष तृप्तैर्भवनं फलौघं वहद्भिरागः खलु बालकैस्त्वं हतो हतो धेनुक इत्युपेत्य फलान्मदद्भिर्मधुराणि लोकैः जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात्। इति श्रीमन्नारायणीये धेनुकासुरवधवर्णनं नाम 53तमं दशकं समाप्तम्। नारायणाखिलगुरू भगवन्नमस्ते। नारायणाखिलगुरू भगवन्नमस्ते। अथ 54तमं दशकं कालियस्य यमुनाहृदे निवासस्य कारणवर्णनम्। त्वत्सेवोत्कःसौभरिर्नाम पूर्वं कालिन्द्यन्तः द्वादशाब्दं तपस्यन् मीनौव्राते स्नेहवान् भोगलोले तार्क्ष्यं साक्षादैक्षताग्रे कदाचित् त्वद्वाहन्तं सक्षुधन्ततृक्षसूनुं मीनं कञ्चित् तक्षतल्लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ताम्। तस्मिन् काले कालियः क्वेलदर्पात् सत्पारातेः कल्पितः भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्दुरापं पयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा विक्षताक्ष्वेलवेगात् पक्षिव्रातः पेतुरभ्रे पतन्तः कारुण्याद्रन् त्वन्मनस्तेन जातम् काले तस्मिन् एकदा सीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धामग्रीष्म भीष्मोष्मतप्ताः गोपाला व्यापिबन् क्ष्वेलतोऽयम् नश्यज्जीवान् विच्युतान् क्ष्मातलेतान् विश्वान् पश्यन् अच्युतं त्वं दयार्द्रः प्राप्तोपान्तं जीवयामासि तद्राक् पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेऽप्युत्थिता गोपसङ्घाः दृष्ट्वाग्रे त्वां त्वत्कृतं तद्विदन्तः त्वामालिङ्गन् दृष्टनाना प्रभावाः गावश्चैव लब्धजीवाः क्षणेन स्फीतानन्दास्त्वां च दृष्ट्वा पुरस्तात् द्रागाववृः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं श्वेलवेगो मुकुन्दे च्युक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगांस्तनोषि तादृग्भूतस्फीतकारुण्यभूमा
रोगात्पाया वायुगेहाधिवास। इति श्रीमन्नारायणीये कालियसे मुनाहृदे निवासस्य कारणवर्णनं नाम चतुःपञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। अथ पञ्चपञ्चाशत्तमं दशकं कालियनर्तनवर्णनम्। अथ वारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् धृतमारिततीरगतिपतुरुं विषमारुतशोषितवर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरन्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतः गुरुभारविकम्पि विजृम्भिजलाम् परिमज्जयति स्म धनुःशतकं तटिनी झटिति स्फुटघोषवती अथ दिक्षु विदिक्षु परिक्षुभित भ्रमितोदरवारिनिनादभरैः उदकादुदकादुरगाधिपतिस्ततिदं त्वदुपान्तमशान्तरूपशान्तमनाः फणशृङ्गसहस्रविनिस्मृमरज्वलदग्निकणोग्रविशाम्बुधरम् पुरतः फणिनं समलोकयथाः बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरीक्षरदुग्रविशश्वसनोष्मभरः स महाभुजगः परिदर्श्य भवन्तमनन्तबलं परिवेष्टयदस्फुटचेष्टमहू अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेप्य निमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरम् फणिबन्धनमाशु विमुच्य जवात् दादुदगम्यतः सुजुषा भवताम् अधिरुह्य ततः फणिराजपणान्नृते भवतः मृदुपादरुचाम् कलशिञ्चितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुल सङ्क्वणितम् जहृषुः पशुपास्तु तुषुर्मुनयः ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समान् त्वमदान्तगदात् इति श्रीमन्नारायणीये कालियनर्तनवर्णनं नाम पञ्चपञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। अथ षट्पञ्चाशत्तमं दशकं कालियमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्पितकुण्डलमण्डलः रुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभि सुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरम् व्यहरथा करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधवपादयः अयि पुरैव चिराय परिश्रुतत्वदनुभाव विलीनहृदोहिताः मुनिभिरप्यवनाप्यत्पथैः सवैरुनुरीश भवन्तमयन्त्रितम्
फणिवधूगणभक्तिविलोकन प्रविकसत्कुरुणाकुलचेतसा फणिपतेर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौव्रजवारिधि मध्यगम् फणिपुरीर्पुनर्करोति विरोधिताम् इति भवद्वचनान्यति मानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाशु विमिश्रितैः समगता स्वजनैर्दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरम् व्रजितुमाक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकुशानुररुन्ध प्रभुदितानथ पालय पालयेत्युदयदार्तरवान पशुपालकान् अवितुमाशुपपातमहानलम् किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीततां परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् इति श्रीमन्नारायणीये कालीमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तपञ्चाशत्तमं दशकं प्रलम्बासुरवधवर्णनम् रामसखः क्वापि दिने कामद भगवन् गतो भवान् विपिनम् सूनुभिरपि गोपानां धेनुभिरभिसंवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरौ वृन्दावनश्रियौ विमलां काण्डीरैः सह बालैः भाण्डीरकमागमो वटं क्रीडन् तावत्तावकनिधनस्पृहयालुर्गोपमूर्तिर्दयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन्निव तेन समन्निबद्धसौहार्दः वटनिकटे पटुपशुपव्याबद्धन् द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्घं बलभद्रकं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगतमन्नमन्यथा भगवन् कल्पितविजेतृवहने समरे परयूथगं स्पदयिततरम् श्रीदामनमधत्ताः पराजितो भक्तदासतां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वाह्यमानेषु रामविजितः प्रलम्बः जहारतन्दूरतो भवद्भीत्या त्वद्दूरङ्गमयन्तन्तं दृष्ट्वा हलिनिविहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपा स हि बलोऽपि चकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषदुष्टं सपदि पिष्टवानेनम् हत्वा दानववीरं प्राप्तं बलमाललिङ्गितप्रेम्णाम् तावन्मिलितो युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बन्निधनमेव मारचयन् कालौ विहाय सद्यः
लोलम्बरुचे हरे हरे क्लेशान् इति श्रीमन्नारायणीये प्रलम्बासुरवधवर्णनं नाम सप्तपञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। अथ अष्टपञ्चाशत्तमं दशकं गोगोपानां धावाग्निमोक्षवर्णनम्। त्वयि विहरणलोले जाल बालजालै प्रलम्ब प्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टा दूरदूरं चरन्त्यः किमपि विपिन किमिन विपिनमैषी काख्यमीशां बभूवुः अनधिगतनिधाघक्रौर्यवृन्दावनान्तात् बहिरिदमुपयाता काननान्धेन वस्ताः तव विरहविषण्णा ऊष्मलग्रीष्मताप प्रसरविसरदम्भा स्याकुलास्तम्भमापुः तदनु सहसहाये दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्यसञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवती हि सर्वतोऽग्निर्जृम्भे सकलहरिति दीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्गाः अर्धदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वं तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु दवदहनोऽसौ पुत्रमुञ्जाटवीसौ सपदे बवृतिरेते हन्तभाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरस्पाटलादि प्रसवनिकरमात्र ग्राह्यघर्मानुभावे त्वयि विमुखविवोच्छैस्तापभारौ वहन्तं तव भजनवदन्तः पङ्कमुच्छोषयन्तं तव भुजवदुदञ्चत् भूरितेजः प्रवाहं तपसमयमनैशेर्यामुनेषु स्थलेषु तदनु जलदजालै त्वद्वपुस्तुल्याभिभाभिः विकसदमलविद्युत् पीतवासो विलासैः सकलभुवनभाजां हर्षदा वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वाङ्गरिष्टं गिरीन्द्रः शिखिकुलनवकेका काकुभिस्तोत्रकारी स्फुटकुटजकदम्बस्तोमपुष्पाञ्जलिं च प्रविदधनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतः विमलसलिलपूरां मानयन् काननेषु तृणममलवनान्ते चारुसञ्चारगाः पवनपुरपते त्वं देहि मे देहसौख्यम् इति श्रीमन्नारायणीये गोगोपानां दावाग्निमोक्षवर्णनं नाम अष्टपञ्चाशत्तमं दशकं समाप्तम् नारायणाखिलगुरु भगवन् नमस्ते। नारायणाखिलगुरु भगवन् नमस्ते। अथ एकोनषष्टितमं दशकं वेणुगानवर्णनम् त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनम्
ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष सम्मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसः क्रमात् त्वद्विलोकनरतास्ततस्ततः गोपिकास्तवनसेहिरे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टियः तद्गतेन मनसा मृगेक्षिणाः वेणुनादमुपकर्ण्य दूरतदः त्वद्विलासकथयाभिरेनिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थितः प्रत्यपूरयत वेणुनालिकां मारबाणधृतकीचरीकुलं निर्विकारपशुपक्षिमण्डलं ध्रावणं च दृशदामपि प्रभु तावकव्यजनि वेणुकूजितं वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवं तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्कभवदङ्गदर्शिनीः खेचरीः खगमृगान् पशूनपि त्वद्वदप्रणयिकाननं च ताः धन्य धन्यमिति नन्वमानयन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेत् त्याकुला मुहुरिमासमामुहन् प्रत्यहं च पुनरित्थमङ्गनाः चित्तयो निजनितादनुग्रहात् बद्धरागविवशा स्वयि प्रभु नित्यमापुरिह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नतस्यान्यभास्यात् तासात्वेकं तद्वयल्लब्धमासीत् भाग्यं भाग्यं पाहि मारुतेशा इति श्रीमन्नारायणीये वेणुगानवर्णनं नाम एकोनषष्टितमं दशकं समाप्तम् नारायणाखिलगुरु भगवन्नमस्ते नारायणाखिलगुरु भगवन्नमस्ते अथ षष्टितमं दशकं गोपीवस्त्रापहरणवर्णनम् मदनातुरचेतसोन्महं भवदङ्घ्रिद्वयदास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्षो गिरिजां समार्चयन् तव नाम कथारथा समं सुदृशः प्रातरुपागता नदीम् उपहारशतैरपूजयन् दयितो नन्दसुतो भवेदिति इति मासमुपाहितौ व्रताः तरलाक्षीरभिवीक्षता भवान् करुणामृदुलो नदीतटं समयासित्तदनुग्रहेच्छया नियमावसितौ निजाम्बरं तटसीमन्यवमुच्चतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः त्रपयानमिताननस्वतः वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुहः विटपन् त्वं तरसाधिरूढवान् इह तावदुपेत्य नीयतां वसनं सुदृशो यथा यथम् इति नर्म मृदुस्मिते त्वयि ध्रुवतिव्यामुमुहेर्वधूर्जनैः अयि जीव चिरं किशोरतः नवदासेरवशीकरोषि किं प्रतिशाम्बरमम्बुजे क्षणे च्युतितस्त्वं स्मितमेव दत्तवान् अधिरुष्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्षताः वसनानखिलान्यनुग्रहम्
पुनरेवङ्गिरमप्यदामुदा विदितन्ननुवो मनीषितं वदितास्विरह वदितारस्विह योग्यमुत्तरं यमुना पुलिने स चन्द्रिकाः क्षणदा इत्यबलास्वमूचिवान् उपकर्ण्यभवन्मुखच्युतं मधुनिष्यन्देवचो मृगीदृशः प्रणयादैवीक्ष वीक्षते वदनाब्जं शनकैर्गृहं गताः इति नन्मनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर त्वरया मे सकला मयावलीम् इति श्रीमन्नारायणीये गोपीवस्त्रापहरणवर्णनं नाम षष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ एकषष्टितमं दशकं यज्वपत्युद्धरणवर्णनम् ततश्च वृन्दावनतोऽति दूरतः वनं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गनाः कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्षा शरणे वनान्तरे किशोरलोकं क्षुदितन्त्रचाकुलम् अदूरतो यज्ञपरान् द्विजानन् प्रतिव्यसर्जयो अदूरतो यज्ञपरान् विजानन् प्रतिव्यसर्जयो दिदिवियाचनान् तान् गतेष्वथोतेष्वभिधाय तेऽभिधां कुमारकेष्वोदनयाचिषु प्रभु श्रुतिस्थिरा अप्यभिनिन्युरुश्रुतिं न किञ्चिदूषुश्च महीसुरोत्तमाः अनादरात् खिन्नधियोऽभिबालकाः समायुयुक्तमिदं हि यज्वसु चिराधवक्ता खलु ते महीसुराः कथं हि भुक्तं त्वयि तैः समर्प्यते निवेदयद्वं गृहिणीजनाय मां दिशेयुरन्नं करुणाकुलायिवाः इति स्मितध्रं भवतेरितागताः ते दारकादारजनयुयाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलः चतुर्विधं भोजरसं प्रगृह्यताः चिरं हृतत्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तूर्णमाययुः विलोकपिञ्छन् चिकुरे कपोलयः समुल्लसत्कुण्डलमाद्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्तताः तदा च काचित्त्वदुपागमोद्यतां सहितहस्त्वादयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहो कृतिन्यसो आदाय भोज्यान्यनुगृह्यता पुनः त्वदङ्गसङ्गस्य पृहोजगृह आदाय भोज्यस्य ननुगृह्यता पुनः त्वदङ्गसङ्गस्पृह योजति गृहम् विलोक्य यज्ञाय विसर्जयन्निमाः चकर्थभृत्या न पिता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वे त्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्धि मे गदान् इति श्रीमन्नारायणीये यज्वपत्युद्धरणवर्णनं नाम एकषष्टितमं दशकं समाप्तम् नारायणाखिलगुरुं भगवन्नमस्ते नारायणाखिलगुरु भगवन्नमस्ते। अथ द्विषष्टितमं दशकम् इन्द्रयागविघातवर्णनम्
कदाचित् गोपालान् विहितमखसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुद्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छत् को वायं जनक भवतामुद्यम इति बभाषे नन्दस्त्वां सुतननुविधेयो मघवतः मखो वर्षे वर्ष सुखयति स वर्षेण पृथिवीं तृणां वर्षायत्तन्निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीवा हि पशवः एते श्रुत्वा वाचं पितुरैर्भवानाः सरसं धिगे तन्नो सत्यं मखवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते इदं तावत् सत्यै यदिह पशवो नः कुलधनं तदा जीव्यायासौ बलिरचलभद्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवा क्षितितले ततस्तेऽप्याराध्या इति जगदि तत्त्वं निजजनान् भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुरुच्छैक्षितिभृते वेदुस्प्रादक्षिण्यं सुभृशु मनमन्नादरयुताः त्वमादः क्षैलात्मा बलिमखिलमाभिरपुरतः अवोचश्चैवन्तान् किमिह वितथं मे निगदितं गिरीन्द्रो नन्वेषस्तबलिमुभ स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ता जवृषुरखिला गोकुलजुषः परिप्रीता याताः खलु भवदुपेत्या व्रजजुषः व्रजय्यावत्तावन्निजमखविभङ्गन् निशमयन् भवन्तं जानन्नप्यधिकरजसा क्रान्तहृदयः ससेहे देवेन्द्रस्वदुपरचितात्मोन्नतिरपि मनुष्यत्वं यातो मधुभिदपि देवेन्द्रविनयं विधत्ते चेन्नष्टस्त्रिदशसदसाङ्कोऽपि महिमा ततश्च ध्वंसिष्ये पशुपहत कस्य श्रियमिति प्रवृत्ता स्वां चेतुं सकिलमघवा दुर्मदनिधिः त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिन्वन् बिभ्राणः कुलिशमय बभ्रेम भगमनः प्रतस्तेरन्यैरन्तर्दहनमरुदात्यैर्विहसितः भवन्माया नैव त्रिभुवनपते मोहयति कम् सुरेन्द्रक्रुद्धश्चेद्विजकरुणया शैलकृपया अनाप्यन्तं कोऽस्माकं नियत इति विश्वास्य पशुपान् अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुतमुरवैरिन्मम गदान् इति श्रीमन्नारायणीये इन्द्रयागविहातवर्णनं नाम द्विषष्टितमं दशकं समाप्तम् नारायणाखिलगुरु भगवन्नमस्ते नारायणाखिलगुरु भगवन्नमस्ते अथ त्रिषष्टितमं दशकं गोवर्धनोद्धरणवर्णनम् ददृशिरे किल तत्क्षणमक्षतस्तनितजुम्भितकम्पितदिक्तटाः सुषुमया भवदङ्गतुलाङ्गताः व्रजपदोपरि वारिधरास्त्वयाम् विपुलकरकमिष्ट्रैः स्तोयधारानिपातैः दिशि दिशि पशुपानां
मण्डले दण्ड्यमाने कुपितहरिकृतान्न पाहि पाहीति तेषां वचनमजित शृण्वन् मा बभीतेत्यभाणि कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहत विहमिति विहतिमिहर्षरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देवगोवर्धनाद्रिं त्वरितमुदमुमूलो मूलतो बालदोर्भ्याम् तदनु गिरिवरस्य प्रोधृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानधस्तात् उपनिषदधस्ताः हस्तपद्मेन शैलम् धावति विधृतशैले बालिकाभिर्वसैः अपि विहितविलासं कीलिलापादिलोले सविधमिलितधेनुरेकास्तेन कण्डु यति सति पशुपालास्तोषमैषन्त सर्वे अतिमहान् गिरिरेश तु वामके करसरोरुहतं धरते चिरम् किमिदमद्भुतमद्रिबलन्मिति त्वदवलोकिभिराकथिकोपकैः अहहधाश्रममुष्यवटोर्गिरिं व्यथितबाहुरसावरोष्पयेत् इति हरिस्त्वयि बद्धविगर्हणः दिवससप्तकमुग्रमवर्षयेत् अचलयत् त्वयि देवपदात्पदं गलितसर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधिः समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कक्षमः इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय माङ्गदात् श्रीमन्नारायणीये गोवर्धनोद्धरणवर्णनं नाम 63तमं दशकं समाप्तम् नारायणाखिलगुरु भगवन् नमस्ते नारायणाखिलगुरु भगवन् नमस्ते अथ 64तमं दशकं गोविन्दपट्टाभिषेकवर्णनम् आलोक्यशैलोद्धरणादिरूपं प्रभावमुच्चैस्तवगोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गदितो निजाय वर्गायता तेन तव प्रभावः पूर्वादिकस्त्वायनुरागवेषामैधिष्ठ बहुमानभारः ततोऽवमानोदिततत्त्वभूतः सुराधिराजः सह दिव्यगव्या उपेत्य तुष्टावननष्टगर्वः सृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्कितमभ्यषिञ्चत् ऐरावतोपाहृतदिव्यगङ्गा पाथोभिरिन्द्रोऽपि च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेदे भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायुन् पिता वारुणपूरुषेण नीतस्वमानेतु मघः पुरीं त्वं तौ वारुणीं कारणमत्यरूपः ससम्भ्रमन्तेन जलाधिपेन
प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्रगेहं पिता वदत्तच्चरितनिजेभ्यः हरिर्विनिश्चित्य भवन्तमेतान् भवत्पदालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तत् त्वदुत्परामन्ये स्वमद्दिदृशस्तान् स्फुरत्परानन्दरसप्रवाहप्रपूर्णकैवल्यमहापयोधौ चिरौ निमग्नः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते करपदरवदेवं देवपुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मां मयेभ्यः इति श्रीमन्नारायणीये गोविन्दपट्टाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते। नारायणाखिलगुरु भगवन्नमस्ते। अथ पञ्चषष्टितमं दशकं गोपीसमागमनवर्णनम्। गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरे कृताशे प्रापूरयो मुरलिका यमुना वनान्ते सम्मूर्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्छयन्तमखिलं भुवनान्तरालम् त्वद्वेणुनादमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेह कृत्य निरता स्तनयप्रसक्ताः कान्तोपसेवनपराश सरोरुहाक्ष्यः सर्वविसृज्य मुरलीरवमोहितास्ते कान्तारदेशमयि कान्ततनो समेताः काशिन्निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्णकृतार्थभूषाः त्वामागताननु तथैव विभूषिताभ्यः तायेव सम्रुरुचिरे तव लोचनाय हारन्नितम्बभुवि काचन धारयन्ती काञ्ची च कण्ठभुवि देव समागता त्वाम् हारित्वमात्मजघनस्य मुकुन्द तुभ्यं व्यक्तं बभाषैव मुग्धमुखी विशेषात् काचित् कुचे पुनरसज्जितकञ्चुलीकां व्यामोहतः परवधूभिर्लक्ष्यमाणा त्वामाययौ निरुपमप्रणयाति भारराजाभिषेकविधये कलशीधरेव काचित् गृहात् किल निरेतुमपारयन्त्यः त्वामेव देवहृदये सुदृढं विभाव्य देहौ विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमाननुधन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यः नार्यो गतः परमहंसगतिं क्षणेन त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन्नमृतमाशु ममश्नुवीय अभ्यागताभिरभितो व्रजसुन्दरीभिः मुग्धस्मिताद्रवदनः करुणावलोकी निःसीमकान्तिजलधिस्त्वमवेक्ष्यमाणः विश्वैकहृत्य हर मे पवनेश रोगान् इति श्रीमन्नारायणीये गोपीसमागमनवर्णनं नाम पञ्चषष्टितमं दशकं समाप्तम्। नारायणाखिलगुरु भगवन्नमस्ते। नारायणाखिलगुरु भगवन्नमस्ते। अथ
षट्षष्टितमं दशकम् गोपीजनाक्लादनवर्णनम् उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितौ विधातुं कृतमपि रपिता जगाथ वाममिव गगनगतं मुनिनिवहं श्रावयितुं जगितकुलवधू धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणीमेनिदृशः परन्दीनाः मामा करुणा सिन्धु परित्यजेतिच्चिरौ विलेपुस्ताः तासां हृदितैर्लपितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसुन्दरयमुना तटान्तवीथीषु गोपीजनोत्तरीयैः आपादितसंस्तरोऽन्यशीदस्त्वम् सुमधुरनर्मलापन्यैः करसङ्ग्रहणैः सचुम्बनोल्लासैः गाढालिङ्गनसङ्घैः त्वमाङ्गनालोकमाकुलीचकृषे वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवशस्वान्तानां कान्तसुभ्रुवामदधाः कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुतत्वान् त्रिजगत्सुन्दरमुपगूह्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधा तुङ्गपयोधर साधु परेरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान् इति श्रीमन्नारायणीये गोपीजनक्लादनवर्णनं नाम षट्षष्टितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तषष्टितमं दशकं रासक्रीडा भगवत्स्थिरोधानादिवर्णनम् स्फुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्षः विलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः एते स्म सर्वः कलिताभिमानः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधान्तावदजातगर्वामतिप्रियं गोपवधूं मुरारे भवानुपादाय गतो विदूरः तया सह स्वैरविहारकारी तिरोहिते तत्त्वयि जाततापाः समं समेतः कमलायताक्षः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारम् हा चूतः चम्पककर्णिकार हा मल्लिके मालति बालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादि तास्त्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति
त्वां भावना चक्षुषि वीक्ष्य काचित्तापं सखीनां द्विगुणीचकारम् त्वदात्मिकास्ता यमुना तटान्ते तवानुचक्षुः क्षिलचेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया विमुक्तान् ददृशुश्च राधाम् ततः समन्ता विपिने समन्ता तमोवतारावधिमार्गयन्त्यः पुनर्विमिष्टा यमुना तटान्ते भृशौ विलेपुश्च जगुर्गुणांस्ते तथा व्यथा सङ्कुलमानसानां व्रजाङ्गनाङ्गां करुणैकसिन्धु जगत्त्रयी मोहनमोहनात्मा त्वं प्रादुरासे रयिमन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तां त्वावीक्ष्य तन्वः सहसा तदानीं किङ्किन्न चक्रुः प्रमदाति भारात् सत्वं गदात् पालय मारुतेश श्रीमन्नारायणीये भागवस्तिरोधानादिवर्णनं नाम सप्तषष्टितमं दशकं समाप्तम् नारायणाखिलगुरु भगवन् नमस्ते नारायणाखिलगुरु भगवन् नमस्ते अथ अष्टषष्टितमं दशकम् गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्णा गोपिका जनाः प्रमथसङ्कुलाः कृष्णा पङ्कजेक्षिणा अमृतधारया कृष्णा संप्लुता इव स्तिमिततान्दधुस्कृष्णा त्वत्परो गताः तदनु काचना कृष्णा त्वत्कराम्बुजम् सपदि गृह्णते कृष्णा निर्विशङ्कितम् घनपयोधरे कृष्णा सन्निधाय साम् पुलकसंवृता कृष्णा तस्तुषीचिरम् तव विभो परा कृष्णा कोमलं भुजम् निजगलान्तरे कृष्णा पर्यवेष्टयत् गलसमुद्गतं कृष्णा प्राणमारुतम् प्रतिनिरुन्धतीव कृष्णा अते हर्षुलाम् अपगतत्रपा कृष्णा कापि कामिनी तव मुखाम्बुजात् कृष्णा पूगचर्वितम् प्रतिगृह्य तत् कृष्णा वक्त्रपङ्कजे निदधति गता कृष्णा पूर्णकामताम् विकरुणो वने कृष्णा संविहाय माम् अपगतोऽसि का कृष्णा त्वामिह स्पृशे इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदाकुले कृष्णा पल्लवीजनैः सममुपागतो कृष्णा यामुने तटे मृदुकुचाम्बरे कृष्णा कल्पितासने कुसृणुभासुरे कृष्णा पर्यशोभताः कतिविधा कृपा कृष्णा केऽपि सर्वतः धृतदयोदया कृष्णा केचिदाश्रिते कतिचिदीदृशाः कृष्णा मादृशेष्वपि त्यभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका राधे नैव शङ्किताम् कठिनता मयि राधे प्रेम कातरे मयि तु चेतसो राधे ऊनुवृत्तये कृतमिदं मयि राधे कूचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेदृशो ममाम् तदिह रम्यतां राधे रम्ययामिनी श्वनुपरोधमिति राधेत्यालपो विभो इति गिराधिका कृष्णा मोदमेदुरैः व्रजवधूजनैः कृष्णा साकमारमन् कलितकौतुको कृष्ण रासखेलने
गुरुपुरीपते कृष्णा पाहि माङ्गदात् श्रीमन्नारायणीये गोपीनां भागवत्समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तम्। नारायणाखिलगुरु भगवन्नमस्ते। नारायणाखिलगुरु भगवन्नमस्ते। अथ एकोनसप्ततितमं दशकं रासक्रीडावर्णनम्। केशपाशधृतपिञ्चिका वितति सञ्चलन्मकरकुण्डलम् हारजालवनमालिका ललितमङ्गरागघनसौरभम् पीतचेलधृतकाञ्चिकाञ्चितमुदञ्चदं सुमणिनूपुरम् रासकेलिपरिभूषितं तव हि रूपमीश कलयामहे। तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डलेऽथ परिमण्डले अन्तरा सकलसुन्दरी युगलमिन्दिरारमण सञ्चरन् मञ्जुलान्तदनुरासकेलिमयि कञ्जनाभसमुपादधा वासुदेव तव भासमानमिह रासकेलिरससौरभम् दूरतोऽपि खलु नारदागदितमाकलय्य कुतुकाकुला वेशभूषणविलासपेशलविलासि नीशतसमावृता नाकतो युगपदागता वियतिवेगतोऽथ सुरमण्डली वेणुनादकृततानदानकलगानरागगतियोजना लोभनीय मृदुपादपातकृततालमेलनमनोहरम् पाणिसङ्क्वणितकङ्कणं च मुहुरं चलन्दम्बितकराम्बुजम् श्रोणिबिम्बजलदम्बरं भजत रासकेलिरसडम्बरम् स्पर्धया विरचितानुगानकृततारतारमधुरस्वरे नर्तनेऽथ ललिताङ्गहारलुलिताङ्गहारमणिभूषणे सम्मदेन कृतपुष्पवर्षमलमुन्मिषद्दिविशदाङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलम् स्पिन्नसन्नतनुवल्लरी तदनु कापि नाम पशुपाङ्गना कान्तमंसमवलम्बते स्म तव कान्तिभारमुकुलेक्षणाम् काचिदाचलितकुन्तला नवपटीरसारघनसौरभम् वञ्चनेन तव सञ्चुचुम्बभुजमञ्चितोरपुरकाङ्कुरा कापि गण्डभुवि सन्निधाय निजगण्डमाकुलितकुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिराविरतिमन्दिरं भुवनसुन्दरं हि नटनान्तरे त्वामवाप्य दधुरङ्गना किमु न सम्मदोन्मददशान्तरम् गानमीश विरतं क्रमेण किल वाद्यमेलनमुपातरम् ब्रह्म सम्मदरसाकुला सदसि केवलं ऋतुरङ्गना नाविदन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बनन्दिवि विलम्बितं किमपरं ध्रुवे मोदसीं निभुवनं विलाप्य विहृतिं समाप्य च ततो विभो केलिसमृदितनिर्मलाङ्गसमघर्मलेशसुभगात्मनां मन्मथा सहनचेतसां पशुपयोषितां सुरतचोदितः स्तावदा कलितमूर्तिराददितमारवीरपरमोत्सवान् केलिभेदपरिलोलिताभिरतिलालिताभिरबलाभिलिः स्वैरमीशननुसूरजापयसि चारुनाम विहृतिव्यधाः
काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभमये विलेसितविलासिनी शतविमोहनम् कामिनीरितिः यामिनीषु खलु कामनीयकनिधे भवान् पूर्णसम्मदरसार्णवङ्कमपि योगि गम्यमनुभावयन् ब्रह्मशङ्करमुखानपीह पशुपाङ्गनासु बहुमानयन् भक्तलोकगमनीय कृष्ण परिपाहि माम्। इति श्रीमन्नारायणीये रासक्रीडावर्णनं नाम 59तमं दशकं समाप्तम्। नारायणाखिलगुरू भगवन्नमस्ते। नारायणाखिलगुरू भगवन्नमस्ते। अथ 70तमं दशकम्। सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं वृषभासुरवधवर्णनं च। इति त्वयिरसाकुलं रमितवल्लभे वल्लभाः कदापि पुरमम्बिका कमितुरम्बिका कानने समेत भवता समन्निशि निषेव्य दिव्योत्सवम् सुखं सुषुपुरग्रसे व्रजपुमुग्रनागस्तदा समुन्मुखमथोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे नृपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य स्पर्शतम् बभौ स च निजान्तनुं समुपसाद्य वैद्याधरीम् सुदर्शनधर प्रभो ननु सुदर्शनाख्योऽस्म्यहम् मुनिं क्वचिदपाहसन्नत् इह मां व्यधुर्वाहसम् भवत्पदसमर्पणान्तमलतां गतोऽस्मित्यसौ स्तुवन्निजपदैययो व्रजपदं च गोपा मुदा कदापि खलु सीरिणा विहरति त्वयि श्रीजनैः जहारधनधानुगस्किल शङ्खचूडो बलाः अतिधृतमनुधृतस्त्वमथ मुक्तनारीजनम् रुरोजितशिरोमणिं हलभृते च तस्या ददाः दिनेषु च सुहृज्जनैः सह वनेषु लीलापरम् मनोभवमनोहरं रसितवेणुनादामृतम् भवन्तममरीदृशाममृतपारणादायिनम् विचिन्त्य किमुनालपन्विरहता पिता गोपिकाः भोजराजभृतकस्त्वत कश्चित् कष्टदुष्टपथदृष्टिररिष्टः निष्ठुराकृतिरपष्ठुनिनादः तिष्ठते स्म भवते वृषरूपी शाक्वरोथ जगती धृतिहारी मूर्तिमेष बृहतीं प्रदधानः पङ्क्तिमाशु परिपूर्ण्य पशूनां छन्दसानिधिमवाप भवन्तम् तुङ्गशृङ्गमुखमाश्वभियन्तं सङ्गृह्य रभसादभियन्तं भद्ररूपमपि दैत्यमभद्रं मर्दयन्नमदयः सुरलोकम् चित्रमद्य भवन् वृषघातात् सुस्थिराजनिवृषस्थितिरुर्व्यां वर्धते च वृषचेतसि भूयान् मोदयित्यभिनुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावत दूरं वीक्षतामयमिहोक्ष विभेदी इत्थमात्तहसितैः सह गोपैः गेहगस्वमववातपुरेषु। इति श्रीमन्नारायणीये सुदर्शनशापमोक्षवर्णनं शङ्खचूडवधवर्णनं वृषभासुरवधवर्णनं चेति सप्ततितमं दशकं समाप्तम्। नारायणाखिलगुरू भगवन् नमस्ते।
नारायणाखिलगुरू भगवन् नमस्ते। अथ एकसप्ततितमं दशकं केशिवधवर्णनं व्योमासुरवधवर्णनं च यत्नेषु सर्वेष्वपि नावकेशी केशी स भोजेषु तुरिष्टबन्धुः त्वां सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वतामेष गतोऽपि रूक्षः नादैः समुद्वेजितः सर्वलोकः भवद्विलोकावधिगोपवाटिं प्रमद्य पापः पुनरापतत्वाम् तार्क्ष्यार्पिताङ्घ्रेस्तव तार्क्ष एषः चिक्षेपवक्षो भुवि नामपादम् भृगोपदाघातकथा निशम्य स्वेनापि शक्यन्तदितीव मोहात् प्रवञ्चयन्नस्य कुराञ्चलन्द्राक् अमुञ्च चिक्षेपितदूरदूरं सम्मूर्छितोऽपि ह्यतिमूर्छितेन क्रोधोष्मणा खादितुमाधृतस्त्वाम् त्वं वाहदण्डे कृतिधीश्च वाहदण्डन्यधास्तस्य मुखे तदानीम् तद्रुद्धिरुद्धश्वसनो गतासुः सप्ती भवन्नप्ययमैक्यमागात् आलम्भमात्रेण पशुसुराणां प्रसादके नूत्नैवाशमेधे कृते त्वया हर्षवशात् सुरेन्द्राः त्वां तुष्टुवुः केशव नामधेयम् कंसायते शौर्यसुतस्त्वमुक्त्वा तन्तद्वधोक्तं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारदेन त्वमभिष्टुतो भूः कदापि गोपैः सह काननान्ते निलायनक्रीडनलोलुपन् त्वाम् मयात्मजः प्राप दुरन्तमायः व्योमाभिदो व्योमचरोपरोधी सचोरपालायितवल्लभेषु चोरायितो गोपशिशून् पशूंश्च गुहासु कृत्वापि दधे शिलाभिः त्वया च बुद्ध्वा परिमर्थितोऽभूत् एवंविधैश्चाद्भुतकेलिभेदैः आनन्दमूर्छामतुलाव्रजस्य पदे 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 नूतनयन्न सीमा परात्परूपिन् पवनेशपायाः इति श्रीमन्नारायणीये केशिवधवर्णनं व्योमासुरवधवर्णनं चेति एकसप्ततितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन् नमस्ते। नारायणाखिलगुरो भगवन् नमस्ते। अथ द्विसप्ततितमं दशकम् अक्रूरस्य गोकुलयात्रावर्णनम् कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमखच्चलतो भवन्तम् आनेतुमेन महिनो दहिनाथशायिन् अक्रूर एष भवदङ्घ्रिपरशिराय त्वद्वर्षनाक्षममनाः क्षितिपालभीत्याम् तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बिम्बभाराम् सोऽयं रथेन सुकृतिं भवतो निवासं गच्छन् मनोरथगणां स्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पति न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्पृक्षामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्व नु वीक्षितः स्यात् इत्थन्निनाय स भवन्मयमेव मार्गम्
भूयक्रमादपि विशन् भवदङ्घ्रिपूतं वृन्दावनं हरिविरिञ्च सुराभिवन्द्यम् आनन्दमग्नैव लग्नैव प्रमोहि किङ्किन्दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्वत भवच्चरणाङ्कितेषु किं भ्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानः गच्छन् भवद्भवनसन्निधिमन्मयासीत् तावद्दर्श पशुदोह विलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्तर्ब्रह्मानुभूतिरससिन्धु मिवोद्वमन्तम् सायन्तनाप्लव विशेष विविक्तगात्रो त्वपीतनीलरुचिराम्बरलोभनीयो नातिप्रपञ्चधृतभूषणचारुवेशो मन्दस्मिताद्रवदनौ स युवान् ददर्श दूराद्रथात् समवरुष्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहम् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहं निनेथ नन्देन साकममितादरमर्चयित्वा तय्यादवं तदुदितानि शमय्य वार्तां गोपेषु भूपतिनिदेशकथा निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः इति श्रीमन्नारायणीये अक्रूरस्य गोकुलयात्रावर्णनं नाम 270तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ 370तमं दशकं भगवतो मथुरा प्रस्थानवर्णनम् निशमय्यतवार्थयानवार्तां दृशमार्ताः पशुपालबालिकास्ताः किमिदं कथन्वितीमाः समवेताः परिदेवितान्यकुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेन नन्यनाथ बत नः किमु दैवमेवमासीत् इति तास्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरन्नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिवः भविता साधु मयैव सङ्गमिश्रः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकार्षिः सविषादभरं सयांस्नमुच्चैः अतिदूरौ वनिताभिरीक्षमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमातृमृगौ विषण्णवृक्षं समतीतो यमुनातटीमयासीः नियमाय निमज्जवारिणी त्वां
नियमाय निमज्जवारिणि त्वाम् अभिवीक्षाथ रथेऽपि गान्धिनेयः विवशो जनिरक्विन्विदौ विभूस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेषु निमज्ज पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे हरिकम्बुगदाम्बुजैः स्फुरन्तम् सुरसिद्धौघपरीतमानुलोके सतदा परमात्मसौख्यसिन्धो विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वाम् किमु शीतलिमामहाञ्जलय्यत् पुलकोऽसामिति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धम् रथवासी पवनेश पाहि मां त्वम्। एते श्रीमन्नारायणीये भगवतो मथुरा प्रस्थानवर्णनं नाम त्रिसप्ततितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते।